माणिक्यरजतस्वर्णभस्म बिल्वादिभूषितं वैद्यनाथपुरे नित्यं देवं वैदेश्वरं भजे। दधिचन्दनमध्वाज्युदुग्धतोयाभिषेचितं वैद्यनाथपुरे नित्यं देवं वैदेश्वरं भजे। उदितादित्यसङ्काशं क्षपाकरधरं वरं वैद्यनाथपुरे नित्यं देवं वैदेश्वरं भजे। लोकानुग्रहकर्तारमात्र त्राणपरायणं वैद्यनाथपुरे नित्यं देवं वैदेश्वरं भजे। ज्वरादि कुष्ठपुर्यन्त सर्वरोगविनाशनं वैद्यनाथपुरे नित्यं देवं वैदेश्वरं भजे। अपवर्गप्रदातारं भक्तकाम्यफलप्रदं वैद्यनाथपुरे नित्यं देवं वैदेश्वरं भजे। सिद्धसेवितपादाब्जं सिद्ध्यादिप्रदमीश्वरं वैद्यनाथपुरे नित्यं देवं वैदेश्वरं भजे। बालाम्बिकासमेतं च ब्राह्मणैः पूजितं सदा वैद्यनाथपुरे नित्यं देवं वैदेश्वरं भजे। स्तोत्रं वैदेश्वरस्येदं यो भक्त्या पठति प्रभोः कृपया देवदेवस्य निरोगो भवति ध्रुवम्।